पञ्चमवर्षे चतुर्थवर्षे सुप्रियः कुत्र गतवान्? कृष्णगोपालः गतवान् वा? शम्भुनाथ वर्तन्ते अनुप्रातभेदाः आसु इति वृत्तेः निरूपणम्। तदनतिरिक्तवृत्तयः वृत्तयः अपि इति तत्र आनन्दवर्धनस्य वाक्येषु आसीत्। वृत्तयः तदनतिरिक्तवृत्तयः अर्थात गुणालंकार अनतिरिक्त अस्तित्वयुक्ता, अर्थात गुणालंकार अस्तित्वेन साकमेव तेषाम् अस्तित्वमपि गतार्थं तदनतिरिक्तवृत्तयः वृत्तयः तो ही शब्दालंकारेषु अन्यतमः अनुप्रासः अलंकारः। अनुप्रासे त्रयः प्रकाराः, कोमलानुप्रासः, परुषानुप्रासः, मध्यमानुप्रासः। एवं अनुप्रासस्य एव तिस्रः जातयः वृत्तिशब्देन उच्यन्ते। किमर्थम्? अनुप्रासस्य भेदाः आतितिष्ठन्ति। अनुप्रासभेदाः वृत्तयः वर्तन्ते अनुप्रातभेदाः आसु इति एतावत्पर्यन्तम् अस्माभिः दृष्टमासीत्। अत्र स्वरूपव्यञ्जनं न्यासं पितृष्वेतासु एतासु वृत्तिषु पृथक् पृथक् अनुप्रासम् उशन्ति कवयः सदा। प्रायः उद्भटस्य श्लोकः उद्भटस्य श्लोकः तत् कार्यं करोति वा? उद्भटस्य श्लोकः भवितुमर्हति। स्वरूपव्यञ्जनं न्यासं पितृष्वेतासु वृत्तिषु पृथक् पृथक् अनुप्रासम् उशन्ति कवयः सदा। स्वरूपव्यञ्जनं न्यासः अर्थात समानाकाराणां व्यञ्जनानां विन्यासः, व्यञ्जनवर्णानां विन्यासः। मधुरया मधुबोधितमाधवी मधुसमृद्धिसमेधितमेधया इति वदति। अनुप्रासः समानवर्णानां तत्र सङ्घटना अथवा संयोजना भवति। तत्र त्रैविध्यं तैः उक्तं। परुषवर्णानां, मध्यमवर्णानां, कोमलवर्णानां। परुषवर्णानां कठोरवर्णानां विन्यासः।
एवं त्रिधा अनुप्रासः कर्तुं शक्यः। तिसृषु वृत्तिषु स्वरूपव्यञ्जनन्यासं पृथक् पृथक् अनुप्रासः इति कवयः इच्छन्ति। तिसृषु वृत्तिषु पृथक् पृथक् वर्णानां स्थापः। अत्र वृत्तौ कठोरवर्णानां विन्यासः, अपरस्यां वृत्तौ कोमलवर्णानाम्, अपरस्यां वृत्तौ मध्यमवर्णानां विन्यासः। ते पृथक् पृथक् अनुप्रासाः एते इति ते कथयन्ति। कदाचित् मया पूर्वम् उक्तमासीत् वाच्य भाङ्कुर्वद्भेगं क्षिम्भरिषुभयभरोद्भ्रान्त इत्यादिकम् उच्यते चेत् परुषानुप्रासः भवति। लताकुञ्जं कुञ्जं मदवदलिकुञ्जं च पलयन् कोमलानुप्रासः भवति। समान आकाराणां वर्णानां विन्यासः। त्रिधा कवयः उशन्ति। उशन्ति नाम ज्ञायते खलु भवति? उशन्ति नाम इच्छन्ति। भवद्भिः कुत्रचित् कारिकायाम् उच्यते वष्टिभागुनिरल्लोकम्। वष्टि इत्यस्य बहुवचनरूपम् उशन्ति। वष्टि नाम इच्छति। कवयः तथा इच्छन्ति। एते पृथक् पृथक् अनुप्रासाः एते इति कवयः इच्छन्ति इति एषः अष्टमशतकस्थः उद्भटः उक्तः। बहु प्राचीनः प्राचीनकालसिद्धान्तः अस्ति। इदानीम् एतस्यां कारिकायां यः अर्थः अथवा तात्पर्यम् उपलभ्यते तदेव किञ्चित् विवरणमपि लोचनकारः। पृथक् पृथक् इति परुषानुप्रासा नागरिका, परुष अनुप्रासयुक्ता अस्ति नागरिका इति वृत्तिः। मसृणानुप्रासा अस्ति उपनागरिका, नागरिका उपनागरिका ग्राम्या इति तिस्रः वृत्तयः। मसृणानुप्रासा उपनागरिका ललिता। मसृणं नाम ज्ञायते वा? मसृणं नाम कोमलं मृदुलं मसृणं। मसृणः अनुप्रासः यस्याः सा मसृणानुप्रासा कोमलवर्णकृत अनुप्रासः सा वृत्तिः उपनागरिका। तस्याः अन्यदपि नाम अस्ति ललिता। नागरिकया विदग्धया उपमिता इति कृत्वा हिन्दीजनाः के बहवः तत्र वाक्यविरामं न जानन्ति। उपनागरिका ललिता चायपानं कर्तुं गतवान् वा? तस्मिन् प्रसङ्गे विरामं स्थापयित्वा गतवान्। नागरिकया विदग्धया उपमिता इति कृत्वा एवं वाक्यविरामः यत्र कुत्रापि हिन्दीजनानां बहु डेञ्जर् भवति। कदाचित् किं भवति, वाक्यस्य अन्वयः अन्यथा भवति। उपनागरिका इति द्वितीया वृत्तिः कोमलवर्णैः अनुप्रासः तत्र कृतः अस्ति इति उच्यते। यथा लताकुञ्जं कुञ्जं मदवदलिकुञ्जम् इत्यादि दृश्यते। उपनागरिका इति नाम्नः किं स्वारस्यं तद्दर्शयेत्। नागरिकया विदग्धया उपमिता इति कृत्वा नागरिका नाम नगरे वर्तमाना स्त्री महिला सा नागरिका इति उच्यते। नागरिकया उपमिता
नगरस्त्रिया उपमिता तुलिता नागरिकया उपमिता नागरिकया विदग्धया उपमिता विदग्ध नागरिक विदग्धा नाम विदग्धा नाम चतुरा बुद्धिशालिनी बुद्धिमती इत्यर्थः उपशब्दस्य उपमिता इत्यर्थः तुलिता तो नाम्नि तथा स्वारस्यं प्राचीनानां नागरिका इति पूर्वं नागरिका परुषानुप्रासा इति मसृणानुप्रासस्य विवरणे तया परुषलक्षणया नागरिकया उपमिता परुषा एव स्यात् खलु मसृण उपनागरिका टौन् एरिया इति भवति तत्र स्यात् सिटी टौन् भवति उपनागरिका मध्यमम् अकोमलम् अपरुषम् इत्यर्थः अतएव वैरग्यविहीन स्वभाव असुकुमार अपरुष ग्राम्यवनिता सादृश्यादियं वृत्तिः ग्राम्या मध्यमानुप्रासस्य अपरं नाम ग्राम्या तत्र मध्यमं कथं भवति अकोमलम् अपरुषम् कोमलम् अपि नास्ति अत्यन्तं कोमलमपि नास्ति अत्यन्तं परुषम् अपि नास्ति अत एव तत्र ग्राम्यवनितायाः सादृश्यं सिद्ध्यति इति लोचनकारः अभिप्रैति प्रायः बसवोद्भटादीनां ग्रन्थम् अधीतवान् ग्राम्यवनितानां पारुष्यमपि नास्ति तथा पारुष्यमपि नास्ति ग्राम्यवनितानां तथा पारुष्यमपि नास्ति तथा कोमलतापि नास्ति वैदग्ध्यविहीन स्वभाव वैदग्ध्यविहीनाः ग्रामीण महिला सत्य तथा चातुर्यं न भवति पुनः स्वभाव असुकुमार स्वभाव तथा सुकुमारा कोमला न सत्यं किञ्चित् कठिना चप्पल आवश्यकम् इति नास्ति एवमेव पादरक्षापराधीनाः पुरप्रदेशीयाः महिला भवान् पुरप्रदेशे अस्ति वा पादरक्षां त्यक्त्वा न गच्छति किञ्चिदितस्ततः भवति इति पीडां प्रदर्शयति सहनसामर्थ्यं न भवति पुरप्रदेशीयानां वित्रावृक्षा दृष्टा चेत् बृहद्वनं जङ्गल जङ्गल भवान् पुरप्रदेशे वा तथा गम्भीररूपेण स्थितः सत्यं वित्रावृक्षा अत्र पञ्चशः वृक्षाः सन्ति किञ्चित् जङ्गल अस्ति अस्माकं प्रदेशे जङ्गल पश्यतु भवतः आश्चर्यभवति तस्मात् ग्राम्यस्त्रीणां किञ्चित् पारुष्यं किन्तु तत् पारुष्यं नागरिकाणां स्त्रीणां यथा पारुष्यं तथा नागरिकाणां स्त्रीणां पारुष्यं स्वभावतः नागरिकस्त्रियः न स्वभावः स्ट्रांग इति उच्यते अस्माकं बहु स्ट्रांग नागरिकाः स्ट्रांग नागरिकाः तथा कोमलाः न भवन्ति नागरिकाः नाम
नगरे वर्तमान न कोमला स्वभावतः इत्युक्तम् परुषानुप्राता नागरिका इत्युक्तम् परुषानुप्राता नागरिका कथम् नागरिकस्त्रियः कथं भवन्ति कोमला इति भवता उच्यते भवान् तत्र गोष्ठे तत् गोमयम् एकत्र क्षिपन्ति खलु प्रतिदिनं गोष्ठतः क्षिपन्ति तत् कदाचित् तत्रत्य सारभागम् अथवा गोमयं पुनः उत्काय अस्माभिः अन्यत्र कुत्रचित् स्थाप्यते तदा तस्य मध्ये श्वेतवर्णीयाः एवं बृहत् जन्तवः एवं करोति किमपि कर्तुं न पारयति बृहत् दृश्यते पुष्टः भवति सम्यक् पुष्टः वर्तते असमर्थः अत्यन्तं शीघ्रं गन्तुं न पारयति दंशनादिकं न कर्तुं न पारयति अर्थात् देहदृष्ट्या असमर्थः कुत्रचित् सम्यक् आश्रयः अस्ति चेत् तत्र सम्यक् शयनं करोति एवं नागरिकाः किन्तु स्वभावतः किम् अस्ति कोमला न परुषः भवान् किमपि करोति चेत् पोलिस् भवान् करोति वा न पोलिस् कम्प्लेण्ट् स्वभावतः अत्यन्तं परुषः परुषानुप्राता नागरिका लोचनकारैः सार्थं ग्रामीणस्त्रियः न कोऽपि शिलां क्षिप्तवान् एवं दृष्ट्वा गच्छति नागरिकायाः एवं शिलाक्षेपः भवति कोर्ट् पर्यन्तं गच्छति एवम् अत्यन्तं सम्यक् उक्तम् वैदग्ध्यविहीनाः ग्रामीणवनिता पुनः स्वभावतः तथा पशुकुमारः स्वभावतः अत्यन्तं कोमला न सहनसामर्थ्यादिकं भवति अत्यन्तं परुषाः इत्यपि असुकुमार अपरुष ग्राम्यवनिताः अदृश्यात् इयं मध्यमा वृत्तिः ग्राम्या इत्युच्यते तत्र तृतीयवृत्तौ तत्र कोमलानुप्रातः परुषानुप्रातः प्रथमवृत्तौ अर्थात् नागरिका वृत्तौ मसृणानुप्रातः उपनागरिका वृत्तौ मध्यमानुप्रातः ग्राम्यवृत्तौ ग्राम्या इति वृत्तयः अनुप्रातजातयः अनुप्रातस्य जातीनां वृत्तिः इति नाम यतोहि जातिम् अवलम्ब्य तत्र अनुप्राताः विभक्ताः दृश्यन्ते वृत्तयः अनुप्रातजातयः न च इह वैशेषिकवत् वृत्तिर्विवक्षिता सत्यम् अत्र येन जातौ जातिमतो वर्तमानत्वं न स्यात् सत्यस्य वैशेषिकमते जातिमान् जातौ न तिष्ठति जातिमान् पदार्थः जातौ न तिष्ठति तर्हि जातिः एव जातिमति तिष्ठति वैशेषिकम् किन्तु अत्र न तथा जातिः अनुप्रातः न जातिः वृत्तिः जातिमान् अनुप्रातः वृत्तौ अस्ति इति वक्तव्यम् तदा जातौ जातिमान् तिष्ठति इति वक्तव्यम् एतद् वैशेषिकमतविरुद्धं भवति अतः तत् स्पष्टीकृतवान् न च इह वैशेषिकवत् वृत्तिः विवक्षिता
येन जातौ जातिमतो वर्तमानत्वं न स्यात्। वैशेषिकवत् यदि स्वीक्रियते, वैशेषिकशास्त्रस्य अध्ययनम् इदानीं परम्परायां न दृश्यते, नैयायिकानामेव प्राबल्यम्। किन्तु पूर्वकालिकं तत्कालिकं यद् आसीत् तद् दृष्ट्वा लोचनकारैः तथा उक्तं, जातिमतो जातौ जातिमतः वर्तमानत्वं न स्यात्। अत्र जातिः वृत्तिः, वृत्तिम् अवलम्ब्य अनुप्रासाः सन्ति, अनुप्रासाः जातिमन्तः, वृत्तिः जातिः। तर्हि वृत्तौ अनुप्रासः वर्तते, जातौ जातिमान् तिष्ठति इति जातम्। अर्थात् घटत्वे घटः अस्ति इति उक्तं जातम्। एतत्तु वैशेषिकमतविरुद्धम्। घटे घटत्वम् अस्ति, घटत्वे घटः नास्ति। अन्यथा अत्र विवक्षितम्, तदनुग्रह एव हि तत्र वर्तमानः। तदनुग्रहे एव तत्र वर्तमानत्वम्। अर्थात् जातौ जातिमतः अङ्गीकारः इति यत् अस्ति तत्कारणेन एव एवम् अनुप्रासाः वृत्तौ सन्ति इति सिद्ध्यति। अनुप्रासाः अलङ्काररूपाः, अलङ्कारान् अतिक्रम्य वृत्तयः न तिष्ठन्ति। तदनतिरिक्तवृत्तयः इति सङ्गमनीयम्। वृत्तिम् अवलम्ब्य अलङ्काराः सन्ति। अलङ्कारः इति उच्यते वृत्तिरपि स्वीकृता भवति। तदनुग्रह तत्सामर्थ्येन एव। एवं मया उक्तं खलु, किञ्चित् बुद्धिजीवी इव प्रयुङ्क्ते, शीघ्रं न ज्ञायते। तर्हि जातौ जातिमति जातिः अस्ति, घटे घटत्वम् अस्ति इत्यादिकं वैशेषिकशास्त्रप्रसिद्धम्। किन्तु भवद्भिः उच्यते जातिमति जातौ जातिमान् अस्ति, घटत्वे घटः अस्ति इति वत्। तथा सम्यक् न भाति खलु, कुत्रापि एवं लोके अस्ति वा चेत् यथा कश्चिदेवं लोचनकारस्य क्लास्मेट् वा न ज्ञायते, कश्चिदा लोकोत्तरे गाम्भीर्ये वर्तन्ते पृथिवीभुजः। सत्यं पृथिवीभुजः नृपाः, पृथिवीभुजः नृपाः गाम्भीर्ये वर्तन्ते। इति लोकोत्तरं गाम्भीर्यं, तादृशे गाम्भीर्ये वर्तते। तत् गाम्भीर्यं नृपतिषु भवेत्। नृपतयः गाम्भीर्येण तथापि लोके इत्थं व्यवहारः अस्ति, लोकोत्तरे हि गाम्भीर्ये वर्तन्ते पृथिवीभुजः इति। इदानीं किं जातं? जातौ जातिमान् तिष्ठति इति लोकव्यवहारतापि सिद्ध्यति इति जातम्। लोकोत्तरे गाम्भीर्ये वर्तन्ते पृथिवीभुजः। अन्यथा गाम्भीर्ये नृपतीनां वर्तमानत्वं न सिद्ध्यति। नृपतिषु गाम्भीर्यं भवति इति चेत् अङ्गीक्रियते। तस्मात् वृत्तयः अनुप्रासादिभ्यः अनतिरिक्तवृत्तयः नाभ्यधिकौ व्यापाराः। वृत्तयः उपनागरिकाद्याः वृत्तयः अनुप्रासादिभ्यः, अनुप्रासादि शब्दालङ्कारतः अनतिरिक्तवृत्तयः, अतिरिक्त अस्तित्वरहिताः
पृथगस्तित्वरहिताः न अभ्यधिको व्यापारः शब्दालंकारतः पुनः अधिको व्यापारं न कुर्वन्ति। सत्यम्। अतः एव व्यापारभेदाभावात् पृथगनुमेयस्वरूपा अपि वृत्तिशब्दस्य न पृथगनुमेयस्वरूपा अपि वृत्तिशब्दस्य व्यापारवाचिनः अभिप्रायः। अपि इति अतएव व्यापार भेदाभावात् न पृथक् अनुमेयस्वरूपा अपि इति पृथक् अनुमेयस्वरूपा अपि इति वृत्तिशब्दस्य व्यापारवाचिनः अभिप्रायः। पूर्वमेव सः प्रदर्शितवान्। कोमलस्य अर्थस्य प्रतिपादने मसृणवर्णानां प्रयोगेन अनुप्रासः कर्तव्यः। अर्थात् तत्र वैदर्भीशैली निष्पन्ना भवति। पुनः मध्यमरूपार्थानां वर्णने मध्यमानुप्रासः आश्रयणीयः। अर्थात् मध्यमानुप्रासवर्णाः मध्यमरसे हास्यादिकं प्रयोक्तुं शक्यते। पुनः सः दीप्तत्व मसृण मध्यम इति प्रयुक्तवान् पूर्वं लोचने। दीप्तरसाः सन्ति वीररसः, भयानकरसः, क्रोधस्थायिभावात्मकः, कोपः एव स्थायिभावः। भयानकरसस्य तु भयमेव स्थायिभावः। विस्मयस्थायिभावः न भवति, उत्साहस्थायिभावात्मकः वीररसः, रौद्ररसः इत्यादिषु रसः दीप्तः भवति। तस्मात् तीक्ष्णवर्णविन्यासः भवेत्। तत्र परुषानुप्रासः, तर्हि परुषानुप्रासे दीप्तरस अभिव्यञ्जनसामर्थ्यं भवति। उपनागरिका तीक्ष्णवर्णान्विता अस्ति न नागरिका परुषानुप्रासा। परुषानुप्रासा अपि क्रोधादिरसाभिव्यञ्जनानुकूला एव। तस्मात् नाभ्यधिकौ व्यापारः। परुष अनुप्रासयुक्ता नागरिकावृत्तिः खलु। नागरिकावृत्तेः व्यापारः रसाभिव्यञ्जनं। रसाभिव्यञ्जनं केन रूपेण? तीक्ष्णवर्णात्मक अन्यत् स एव व्यापारः नागरिकावृत्तेः। तस्मात् नाभ्यधिकं व्यापारः। एवं व्यापारभेद अभावात् मसृणानुप्रासः शृंगाराद्यभिव्यञ्जन व्यापारवती अस्ति। मसृणानुप्रासः शृंगारादि अभिव्यञ्जन व्यापारवान् अस्ति। उपनागरिकावृत्तिः अपि तथा एव। तस्मात् व्यापारभेदः व्यापारभेद अभावात् न पृथक् अनुमेयस्वरूपा अपि न भवति। पृथक् तस्य ज्ञानं सम्पादनीयं, पृथक्तया सा ज्ञेया इति तु न भवति। समानव्यापारवत्त्वात् इति कारणेन वृत्तिशब्दस्य व्यापारवाचि इति वृत्तिशब्दस्य व्यापारवाचिनः अभिप्रायः। एवं वृत्तिः नागरिका उपनागरिका ग्राम्या इति व्यापारवाचिनः वृत्तिशब्दस्य इत्थमभिप्रायः। इत्थमभिप्रायः नाम अनुप्रासादिभ्यः पृथक् अस्तित्वं, पृथक् स्वरूपं, पृथक् व्यापारः तासां नास्ति।
अनुप्रासादिभ्यः पृथक् अस्तित्वं, पृथक् स्वरूपं, पृथक् व्यापारः इति नास्ति। प्राचीनानां सिद्धान्तः इत्थमस्ति, अभाववादिनः प्राचीनाः एव। आनन्दवर्धनः तेषां वादं न श्रुतं, तथा प्राचीनः। अनतिरिक्तत्वादेव वृत्तिव्यवहारो भावनादिभिः न कृतः। एवं वृत्तीनां शब्दालङ्कारादितः अतिरिक्तत्वं नास्ति इति हेतोः भामहादयः वृत्तिव्यवहारमेव न कृतवन्तः। अनुप्रासस्य प्रतिपादनेनैव वृत्तीनां प्रतिपादनं समाप्तम्। अनतिरिक्तत्वादेव वृत्तिव्यवहारः भामहादिभिः न कृतः। उद्भटादिभिः प्रयुक्ते अपि तस्मिन् न अर्थः कश्चित् अधिकः हृदयप्रपथम् अवतीर्णः। उद्भटादियः भटोद्भटः इति कश्चित् आसीत्, सः एव उद्भटः। उद्भटादिभिः कदाचित् एवं प्रयुक्ते अपि, अर्थात् अनुप्रासानां प्रतिपादनमपि कृतं, वृत्तीनामपि पृथक् प्रतिपादनं कृतं। नागरिकायाः इत्थं लक्षणं तत् कार्यमस्ति इत्यादिकं वर्णितं। तथापि तस्मिन् न अर्थः कश्चित् अधिकः हृदयपथम् अवतीर्णः। कश्चित् अधिकः कश्चित् अर्थः न हृदये न स्फूर्तः, हृदयपथं न अवतीर्णः। अर्थात् अनुप्रासानां यद् लक्षणं, यः व्यापारः, स एव व्यापारः, तदेव लक्षणं वृत्तीनामपि इति चिन्तयति। एतेन अभिप्रायेण वदति गताः श्रवणगोचरम्। तदनतिरिक्तवृत्तयो वृत्तयः अपि गताः श्रवणगोचरम् इति आनन्दवर्धनस्य ग्रन्थे लिखितम्। यदि गताः श्रवणगोचरम् अर्थात् श्रुतिपथम् आगताः सन्ति, वयं जानीमः अभाववादिनः तथा कृते। अर्थात् वृत्तयः अपि कदाचित् केषाञ्चित् दृष्ट्या काव्ये शोभाकारिकाः सन्ति, तास्तु अस्माभिः ज्ञायन्ते, ताः अपि गताः श्रवणगोचरम्। रीतयश्च वैदर्भी प्रभृतयः इति लिखितम् आनन्दवर्धनेन, तद्विवृणोति रीतयश्च इति। तदनतिरिक्तवृत्तयः अपि गताः श्रवणगोचरम् इति सम्बन्धः। रीतयः अपि तदनतिरिक्तवृत्तयः गताः श्रवणगोचरम्। किमर्थं? तदनतिरिक्तवृत्तयः रीतयः अपि सत्यम् अनतिरिक्तवृत्तयः एव। एकवारं पठामि। तच्छब्देन अत्र माधुर्यादयो गुणाः तेषां च समुचितवृत्त्यर्पणे यत् अन्योन्यमेलन क्षमत्वेन पानक इव गुडमरीचादिरसानां सङ्घातरूपदागमनं दीप्त ललित मध्यम वर्णनीय विषयं गौडीय वैदर्भ पाञ्चाल देश हेवाक प्राचुर्य दृशा तदेव त्रिविधं ऋजुक्तं। सत्यम् एतत् इत्थं प्रदर्शयितुं शक्यते। शब्दालङ्कारः तत्र अन्यतमः अनुप्रासस्य त्रयः प्रकाराः।
मसृणानुप्रास। तृतीयः मध्यमानुप्रास। अनुप्रासेषु वैविध्यमुक्तम्। परुषानुप्रासः इति कथं रूपसिद्धिः इति चेत् नागरिकावृत्तौ एते वर्णाः निक्षिप्ताः। यथा क्षीरं कस्यचित् पात्रे स्थाप्यते, तस्य पुनः दध्नः मिश्रणं किञ्चित् क्रियते, प्रातः तत् पात्ररूपेण दधि तिष्ठति। एवं पात्रं यादृशं तथा तिष्ठति। एवं पात्रस्थानीया दधिस्थानीय अनुप्रासः। तस्मात् नागरिका, नागरिकायाः लक्षणमेव कठोरता। परुषानुप्रासस्य लक्षणं कठोरता। मसृणानुप्रासः उपनागरिक। नागरिका उपनागरिका ग्राम्य वैदर्भी गौड़ी पाठ्या। एवं परुषानुप्रासे यादृश वर्णविन्यासः सः वर्णविन्यासः वस्तुतः गौड़ी शैल्याम् अन्तर्भवति, गौड़ी रीतौ अन्तर्भवति। मसृणानुप्रासालङ्कारः यः अस्ति तत्र यादृश वर्णविन्यासः, वर्णविन्यासस्य नाम उपनागरिका इति वस्तुतः वैदर्भ्यां पर्यवस्यति। मध्यमानुप्रासः ग्राम्यावृत्तिः इत्युच्यते, पाञ्चाल्यां पर्यवस्यति। तस्मात् एतत् अनतिरिक्तवृत्तयः एताः अपि एताः अत्रैव अन्तर्भवन्ति। यथा कठोरवर्णविन्यासः क्रियते चेत् नागरिकावृत्तिरपि उत्पद्यते। अत्र गौडीशैली अपि उत्पद्यते। कोमलवर्णाः विन्यस्यन्ते चेत् तत्र उपनागरिकावृत्तिः अपि उत्पद्यते, वैदर्भीशैली अपि उत्पद्यते। तस्मात् एतद् अन्तर्गताः एव ताः। तदतिरिक्तवृत्तयः वृत्तयः पुनः रीतयः। स्पष्टमुक्तवान् लोचनकारः स्पष्टं प्राचीनसिद्धान्तानुसारेण तद्विवृतः। वस्तुतः किञ्चित् क्लिष्टमस्ति व्याख्यानं, सम्यक् व्याख्यानम्। एवं त्रिधा विभागः किमर्थं कृतः इति चेत् सः दर्शयति। माधुर्यादयो गुणाः त्रयः सन्ति। माधुर्यम्, ओजः, प्रसादः, तदपि लिखामि। ओजः, माधुर्यम्, प्रसादः। रसाः, रौद्ररसः, वीररसः, भयानकरसः,
बीभत्सरसः, माधुर्ये शान्तरसः, शृंगाररसः, करुणरसः, प्रसाद हास्यरसः अथवा सर्वे रसाः प्रधानः। रसानुसारेण गुणानुसारेण वर्णविन्यासः आवश्यकः, अर्थात गुणाभिव्यञ्जनानुकूलतया वर्णविन्यासः आवश्यकः। वर्णविन्यासस्य शय्या नागरिकावृत्तिः इत्युच्यते। रीतिः इत्यपि उच्यते, गौणी वैदर्भी रीतिः इत्यपि उच्यते। शय्या बेड एवं संबंधः कल्पितः। रसानुगुण शब्दार्थ चिंता स्तिमित चेतसः क्षणं स्वरूपस्पर्शोत्था प्रज्ञे प्रतिभाकवेः इति महिमभट्टस्य वाक्यम्। रसानुगुण शब्दार्थ चिंता स्तिमित चेताः कविः भवेत्। रस एव सारभूतः अर्थः काव्ये। वाग्वैदग्ध्य प्रधानेपि रस एवात्र जीवितम् इति यदुक्तं वास्तविकम् अस्ति। काव्यस्यात्मा स एव अर्थः तथा चादिकवेः पुरा इति आनन्दवर्धनापि अत्र प्रतिपादयिष्यति। वस्तुतः काव्यस्य आत्मा नाम रस एव। दर्पणग्रन्थे यदुक्तवान् काव्यस्य आत्मा ध्वनिः इत्यत्र किं त्रिरूपो ध्वनिः काव्यस्य आत्मा उत रसादिमात्रो ध्वनिः। त्रिरूपः ध्वनिः इति चेत् प्रहेलिकादौ अतिव्याप्तिः तत्रापि वस्तुध्वनिः अस्ति। रसादिध्वनिः काव्यात्मा इति उच्यते चेत् ओम् इति ब्रूमः। रसादिः एव काव्यात्मा इति कण्ठोक्त्या उक्तवान् अस्ति आनन्दवर्धन। अथापि वृथा पूर्वपक्षं निर्माय ग्रन्थं वर्धयति विश्वनाथ। काव्यस्यात्मा स एव अर्थः स्पष्टतया रसरूपी अर्थ एव वस्तुतः काव्यात्मा। ध्वनिः इति शब्देन वस्तुतः त्रयः अपि दृश्यते। अथापि काव्यात्मना रसः वक्तव्यः। पुनः कवेः काव्योत्पत्तिः अपि कथं भवति? आनन्दः कवौ पूर्वं जायते, स्व आनन्दानुभवं तत् शब्दार्थाभ्यां प्रकटयति, तदा काव्यं भवति। तादृशशब्दार्थविन्यासं श्रुत्वा पठित्वा ज्ञात्वा वा कस्यते कविना अनुभूतः आनन्दः यः अस्ति तमेव आनन्दमनुभवति। तस्मात् काव्यस्य उत्पत्तौ मूलम् आनन्दानुभवः। मध्येपि आनन्दानुभवः तिष्ठेत्, अन्यथा पठनात् परम् आनन्दानुभवः न भवति। एवं सर्वत्र व्यापकः आनन्दः काव्ये। तस्मात् रसानुगुणशब्दार्थचिन्ता सीमितचेताः कविः भवति। रसः यादृशः तादृशवर्णनं कर्तुं तादृशशब्दार्थविन्यासं कविः अन्विष्यति। तदा रसः कीदृशः? रौद्रः चेत् पुरुषानुप्रासः अथवा गौरीशैली नागरिकावृत्तेरवलम्बनम् एव भवति। माधुर्यादयो गुणा तेषां च समुचितवृत्त्यर्पणे यत् अन्योन्य मेलनक्षमत्वेन पानके इव गुडमरीचादिरसानां संघातरूपतागमनम्। एवं समुचितवृत्त्यर्पण गुणः यादृशः तादृशवृत्तौ शब्दानाम् अर्पणं कर्तव्यं, शब्दानां स्थापनं कर्तव्यं। तदा किं भवति? प्रमाणकरसे गुणमरीचादीनां समुचितं मिश्रणं यथा भवति तत् संघातरूपतागमनं नाम सम्यक् सम्मिश्रणरूपतापादनम्।
दीप्त ललित मध्यम वर्णनीय विषयं तद्भवति। दीप्तम् एतत् ओजः, ललितं माधुर्यं मकरं, मध्यमम् अस्ति तादृश विषययुक्तं तद्भवति। तत्र गौडीय वैदर्भ पाञ्चाल देशसेवास प्राचुर्यं दृश्यते। अत्र अस्ति सेवासः इति शब्दः। सेवासः इति बहु अप्रसिद्धः शब्दः। मया कुत्रचित् ग्रन्थे न पठितः, एवं केवलं कोशे अस्ति, न कोऽपि प्रयोगः